ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दुष्ट्या युद्धाय समुपस्थितम्। दैवतेश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्य भविद्राम मगस्त्यो भगवान् ऋषिः। राम राम महाबाहो। తాకట్లో ఉన్న మీ బంగారాన్ని విడిపించి ఆ రోజు ఆన్లైన్ రేటుకి కొంటాం. శర్మ గోల్డ్ కంపెనీ. శృణు గుహ్యం సనాతనం येन सर्वान् नरीन् वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शुभं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमना मयूर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवतात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पादिगवस्तिभिः। एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः। वसवः सान्ध्या हस्विनौ मारुतो मनुः वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्याः खगः पूषा खपस्तिमान् सुवर्णसदृशो भानुः सुवर्णरेता दिवाकरः। हरिद्वसा सहस्रार्ची सप्त सप्तिर्मरीचिमान् तिमिरोन्मथन शम्भु सप्ताष्टमार्ताण्डां सुमा। हिरण्यगर्भशिशिरसप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्कः शिशिरनाशनः। व्योमनाथस्तमो वेधि रुक्मजु सामपारगः घनवृष्टिरपामित्रो विन्ध्यावीधिप्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः। नक्षत्र ग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः। जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमः उग्राय वीराय सारङ्गाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। सप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रवये लोकसाक्षिणे। नासायत्येष वैभूतं तथैव सृजति प्रभुः। प्यायत्येष तपत्येष वर्षत्येष गभस्तिभिः। एष सुप्तेषु जाग्रत्ति भूतेषु परिनिष्ठतः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा। वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वयेषु रविः प्रभुः। येन मापत्सु कृत्येषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन्नावसीदति राघवा। पूजया स्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत् त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि। एवमुक्त्या तदागस्तो जगाम च यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य जप्त्या तु परं हर्षमवाप्तनवान्। विराचम्या शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागम। सर्वयत्नेन महतावधे तस्य धृतोऽभवत्। अधरविवदनिरीक्षा रामं मुदितमानः परमं प्रहृष्यमाणः। निशीचरपति संशयं विदित्वा सुरगणमध्यगतोत्सर्वरेति। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं। रावणं चाग्रतो दुष्ट्या युद्धाय समुपस्थितं। दैवतेश्च समागम्य द्रष्टुमभ्यागतोरणम्। उपागम्य भविद्राम मगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यं सनातनं। येन सर्वान् नरीन् वत्सा समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं। जयावहं जपे नित्यमक्षयं परमं शुभं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं। चिन्ताशोकप्रशमना मयूर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं। पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवतात्मको हेष तेजस्वी रश्मिभावनः। एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः। वसवः। సాంధ్యా అశ్వినౌ మారుతో మనుః వాయుర్వహ్ని ప్రజాః ప్రాణా ఋతుకర్తా ప్రభాకరः ఆదిత్యः సవితా సూర్యాః ఖగః పూషా గभस्तिमान् సువర్ణసదృశో భానుః సువర్ణరేతా దివాకరः హరిద్వస సహస్రార్చి సప్త సప్తిర్మరీచిమాన్ తిమిరోన్మథన శంభూ సప్తాష్టమార్తాండాం సుమా హిరణ్యగర్భశిశిర సప్తనో భాస్కరో రవిః అగ్నిగర్భోదితేః పుత్ర శంఖः శిశిరనాశనः వ్యోమనాథస్తమో వేధి రుగ్మజు సామపారగः ఘనవృష్టి రపామిత్రో వింధ్యా వీధి ప్లవంగమః ఆతపీ మండలీ మృత్యుః పింగళः సర్వతాపనः రవిర్విశో మహాతేజో రక్తः సర్వభవోద్భవः నక్షత్ర గ్రహతారణా మధిపో విశ్వభావనः తేజసామపి తేజస్వి ద్వాదశాత్మాన్ నమోऽస్తు తే. నమః పూర్వాయ గిరయే పశ్చిమాయాద్రయే నమః జ్యోతిర్గణానాం పతయే దినాధిపతయే నమః జయాయ జయభద్రాయ హర్యస్వాయ నమో నమః నమో నమః సహస్రాంశో ఆదిత్యాయ నమో నమః నమః ఉగ్రాయ వీరాయ సారంగాయ నమో నమః నమః పద్మప్రబోధాయ మార్తాండాయ నమో నమః బ్రహ్మేశానాచ్యుతేశాయ సూర్యాయాదిత్యవర్చసే భాస్వతే సర్వభక్షాయ రౌద్రాయ వపుషే నమః తమోఘ్నాయ హిమఘ్నాయ శత్రుఘ్నాయామితాత్మనే కృతఘ్నఘ్నాయ దేవాయ జ్యోతిషాం పతయే నమః సప్తచామీకరాభాయ వగ్నయే విశ్వకర్మణే నమస్తమోభినిఘ్నాయ రవయే లోకసాక్షిణే నాసాయత్యేష వైభూతం తథైవ సృజతి ప్రభుః ప్యాయత్యేష తపత్యేష వర్షత్యేష గభస్తిభిః ఏష సుప్తేషు జాగ్రత్తి భూతేషు పరినిష్ఠతః ఏష చైవాగ్నిహోత్రం చ ఫలం చైవాగ్నిహోత్రిణా వేదాశ్చ క్రతవశ్చైవ కృతూనాం ఫలమేవ చ యాని కృత్యాని లోకేషు సర్వయేషు రవిః ప్రభుః येन మాపత్సు కృత్యేషు కాంతారేషు భయేషు చ కీర్తియన్ పురుషః కశ్చిన్నావసీదతి రాఘవ పూజయా స్వైనమేకాగ్రో దేవదేవం జగత్పతిం ఏతత్ త్రిగుణితం జప్త్యా యుద్ధేషు విజయిష్యసి అస్మిన్ క్షణే మహాబాహో రావణం త్వం వదిష్యసి ఏవముక్త్యా తదాగస్తో జగామ చ యథాగతం ఏతచ్ఛత్వా మహాతేజా నష్టశోకో భవత్తదా ధారయామాస సుప్రీతో రాఘవః ప్రయతాత్మవాన్ ఆదిత్యం ప్రేక్ష్య జప్త్యా తు. परं हर्षमवाप्तनवान्। विराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागम। सर्वयत्नेन महतावधे तस्य धृतोऽभवत्। अधरविवद निरीक्ष्य रामं मुदितमानः परमं प्रहृष्यमाणः। निशीचरपति संशयं विदित्वा सुरगणमध्यगतोत्सर्वरेति। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं। रावणं चाग्रतो दुष्ट्या युद्धाय समुपस्थितम्। दैवतेश्च समागम्य द्रष्टुमभ्यागतो रणम्। उपागम्य भविद्राम मगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यं सनातनं। येन सर्वान् नरीन् वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं। जयावहं जपे नित्यमक्षयं परमं शुभं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं। चिन्ताशोकप्रशमना मयूर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं। पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवतात्मको हेष तेजस्वी रश्मिभावनः। एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः। वसवः सान्ध्या हस्विनौ मारुतो मनुः। वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्याः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुः सुवर्णरेता दिवाकरः। हरिद्वसा सहस्रार्ची सप्त सप्तिर्मरीचिमान्। तिमिरोन्मथन शम्भु सप्ताष्टमार्ताण्डां सुमा। हिरण्यगर्भशिशिरसप्तनो भास्करो रविः। अग्निगर्भोदितेः पुत्रा शङ्कः शिशिरनाशनः। व्योमनाथस्तमो वेधि रुक्मजु सामपारगः। घनवृष्टिरपामित्रो विन्ध्यावीधिप्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। रविर्विशो महातेजो रक्तः सर्वभवोद्भवः। नक्षत्र ग्रहतारणा मधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायात्रये नमः। ज्योतिर्गणानां पतये दिनाधिपतये नमः। जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्राय। उग्राय वीराय सारङ्गाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। सप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रवये लोकसाक्षिणे। नासायत्येष वैभूतं तथैव सृजति प्रभुः। प्यायत्येष तपत्येष वर्षत्येष गभस्तिभिः। एष सुप्तेषु जाग्रत्ति भूतेषु परिनिष्ठतः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा। वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वयेषु रविः प्रभुः। येन मापत्सु कृत्येषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव। पूजया स्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि। एवमुक्त्या तदागस्तो जगाम च यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य जप्त्या तु परं हर्षमवाप्तनवान्। विराचम्या शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महतावधे तस्य धृतोऽभवत्। अधरविवदनिरीक्षा रामं मुदितमानः परमं प्रहृष्यमाणः। निशीचरपति संशयं विदित्वा सुरगणमध्यगतोत्सर्वरेति। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं। रावणं चाग्रतो दुष्ट्या युद्धाय समुपस्थितं। दैवतेश्च समागम्य द्रष्टुमभ्यागतोरणम्। उपागम्य भविद्राम मगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यं सनातनं। येन सर्वान् नरीन् वत्सा समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं। जयावहं जपे नित्यमक्षयं परमं शुभं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं। चिन्ताशोकप्रशमना मयूर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं। देवासुर नमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवतात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पादिगवस्तिभिः। एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः। वसवः सान्ध्या हस्विनौ मारुतो मनुः वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्याः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः सुवर्णरेता दिवाकरः। हरिद्वसा सहस्रार्ची सप्त सप्तिर्मरीचिमान् तिमिरोन्मथन शम्भु सप्ताष्टमार्ताण्डां सुमा। हिरण्यगर्भशिशिरसप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्कः शिशिरनाशनः। व्योमनाथस्तमो वेधि रुक्मजु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधिप्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः। नक्षत्र ग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः। जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांसो आदित्याय नमो नमः। नमः उग्राय वीराय सारङ्गाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। सप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रवये लोकसाक्षिणे। नासायत्येष वैभूतं तथैव सृजति प्रभुः प्यायत्येष तपत्येष वर्षत्येष गभस्तिभिः। एष सुप्तेषु जाग्रत्ति भूतेषु परिनिष्ठतः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा। वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वयेषु रविः प्रभुः। येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघवा। पूजया स्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत् త్రిగుణితం జప్త్యా యుద్ధేషు విజయిష్యసి. అస్మిన్ క్షణే మహాబాహో రావణం త్వం వధిష్యసి. ఏవముక్త్యా తదాగస్తో జగామ చ యథాగతం. ఏతచ్ఛత్వా మహాతేజా నష్టశోకో భవత్తదా. ధారయామాస సుప్రీతో రాఘవః ప్రయతాత్మవాన్. ఆదిత్యం ప్రేక్ష్య జప్త్యాతు పరం హర్షమవాప్తనవాన్. విరాచమ్య శుచిర్భూత్వా ధనురాదాయ వీర్యవాన్. రావణం ప్రేక్ష్య హృష్టాత్మా యుద్ధాయ సముపాగమ. సర్వయత్నేన మహతావధే తస్య ధృతోభవత్. అధర వివద నిరీక్ష రామం ముదితమానః పరమం ప్రహృషమాణః. నిశీచరపతి సంశయం విదిత్వా సురగణ మధ్యగతోత్సర్వరేతి.